अंत्यश्च भवनश्चाधिपतिश्च विनादेवहोन्मनो यज्ञवेर्बृहस्पतिरुत्तावदानिशिषे सद्विश्वे देवासोक्तवाच पृथिवीमाता मामाहिंसेर् मधुमनिश्चे मधुजनिश्चे मधुक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकम् विसृजेन्या अमनुष्ये एभ्यत्तमा देवा अवन्तो सौभाग्यै पितरो न मदन्तु ओम शांति शांति शांतिः ओम शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्नो शन्नो मित्रस्य वरुणः शन्नो भवत्पर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्ष ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ओम शांति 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 మీరు చదువు అరవై ఎంత చక్కగా సుగంధంగా ఉన్నాయో దీన్ని ఏమంటారు ఇక్కడ? కస్ కస్ ఇంగ్లీషు సుగంధ మలబి